श्री आंजनेय द्वादश नाम स्तोत्रम्। हनुमानं जनासुनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसकः पिङ्गाक्षोमितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवश्च दर्पः द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानं जनासुनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसकः पिङ्गाक्षोमितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवश्च दर्पः द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानं जनासुनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसकः पिङ्गाक्षोमितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवश्च दर्पः द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानं जनासुनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसकः पिङ्गाक्षोमितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवश्च दर्पः द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानं जनासुनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसकः पिङ्गाक्षोमितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवश्च दर्पः द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानं जनासुनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसकः पिङ्गाक्षोमितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवश्च दर्पः द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानं जनासुनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसकः पिङ्गाक्षोमितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवश्च दर्पः द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानं जनासुनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसकः पिङ्गाक्षोमितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवश्च दर्पः द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः
तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानं जनासुनुः वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवश्च दर्पः। 12 नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानं जनासुनुः वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवश्च दर्पः। 12 नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानं जनासुनुः वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवश्च दर्पः। 12 नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानं जनासुनुः वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवश्च दर्पः। 12 नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानं जनासुनुः वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवश्च दर्पः। 12 नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानं जनासुनुः वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवश्च दर्पः। 12 नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानं जनासुनुः वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवश्च दर्पः। 12 नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानं जनासुनुः वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवश्च दर्पः। 12 नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः
तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानं जनासुनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसकः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः 12 नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानं जनासुनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसकः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः 12 नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानं जनासुनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसकः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः 12 नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानं जनासुनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसकः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः 12 नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानं जनासुनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसकः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः 12 नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। इति श्री आञ्जनेय 12 नाम स्तोत्रम् श्री हनुमतार्पणमस्तु। ओम हनुमते नमः।